ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथाष्टाविंशोऽध्यायः। श्रीशुक उवाच। एकादश्यां निराहारः समभ्यर्च्य जनार्दनं स्नातुं नन्दस्तु कालिन्द्या। द्वादश्यां जलमाविशत् तं गृहीत्वा नयद्भृत्यो वरुणस्यासुरोऽन्तिकम् अभिज्ञायासुरीं वेलां प्रविष्टमुदकं निशि। चुक्रुशुस्तम पश्यन्तः कृष्णरामेति गोपकाः। भगवांस्तदुपसृत्य पितरं वरुणाहृतं तदन्तिकं गतो राजन् स्वानामभयदो विभुः। प्राप्तं वीक्ष्य हृषीकेशं लोकपालः सपर्यया। महत्या पूजयित्वाह तद्दर्शनमहोत्सवः। वरुण उवाच। अद्य मे निभृतो देहो दैवार्थोऽधिगतः प्रभो। त्वत्पादभाजो भगवन् नवापुः पारमध्वनः। नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने। न यत्र श्रूयते माया लोकसृष्टिविकल्पना। अजानता मामकेन मूढेना कार्यवेदिना। आनीतोऽयं तव पिता तद्भवान् क्षन्तुमर्हति। ममाप्यनुग्रहं कृष्ण कर्तुमर्हस्यसे सदृक्। गोविन्दनीयतामेष पिता ते पितृवत्सल। श्रीशुक उवाच। एवं प्रसादितः कृष्णो भगवानीश्वरेश्वरः। आदायागात् स्वपितरं बन्धूनां चावहन् मुदं। नन्दस्त्वतीन्द्रियं दृष्ट्वा लोकपालमहोदयं। कृष्णे च सन्नतिं तेषां ज्ञातिभ्यो विस्मितो ब्रवीत्। ते त्वौ सुख्यधियो राजन् मत्वा गोपास्तमीश्वरम्। अपि नः स्वगतिं सूक्ष्मा मुपाधास्य दधीश्वरः। इति स्वानां स भगवान् विज्ञायाखिलदृक्स्वयं। सङ्कल्पसिद्धये तेषां कृपयैतदचिन्तयत्। जनो वै लोक एतस्मिन् न विद्या कामकर्मभिः। उच्चावचासु गतिषु न वेदः स्वां गतिं भ्रमन्। इति सञ्चिन्त्य भगवान् महाकारुणिको हरिः। दर्शयामास लोकं स्वं गोपानां तमसः परम्। सत्यं ज्ञानमनन्तं यद् ब्रह्मज्योतिः सनातनं। यद्धि पश्यन्ति मुनयो गुणापाये समाहिताः। ते तु ब्रह्महृदं नीता मग्नाः कृष्णेन चोद्धृताः। दधिशुर्ब्रह्मणो लोकं यत्राक्रूरोऽध्यगात्पुरा। नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः। कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धेष्टाविंशोऽध्यायः।
श्रीकृष्णार्पणमस्तु।